श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्री हयग्रीव विंशतिः कवितार्जिककल्लोलिकन्याककान्तावक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। वन्दे वेङ्कटेशार्यं वत्सवंशैकमौक्तिकं वात्स्यश्रीवरदाचार्यवत्सं वत्सलमानते लक्ष्मीतुरङ्गानन बाहवस्ते चत्वार एवं न कथं नु पादाः इत्यानतश्री चतुराननोक्तिः शृण्वन् हयास्यः स्मितमातनोति। सुधां शुबिम्बात् तव वासभूतात् सुधां शुखण्डा दशदा विलग्राः नकात्मना त्वच्चरणाग्रदेशे सुधामयीं नः फणितं दिशन्ति। बिभर्ति यत्स्वां मनुजो निजान्तः कलानिधिः स्यात् स इहेति सत्यं वहन्निजान्तः सततं स एषः कलानिधिस्तत्र निदर्शनं नः। जङ्गा त्वदीया नयनाभिरामा जङ्गालतामेव ददाति वाचाम्। प्रवाह भूम्नीति विभाति चित्ते प्रभाद एवं महतां न मिथ्या न कानि यस्ते हृदये विदत्ते नवानि मान्यानि मनोहराणि न कानि तस्यापथसङ्गतानि भवन्ति विद्वत्ततिभिस्सुतानि। रम्भादिवाह्नरमणीय तनुप्रकारा रामा रमासि रमणी मणिरत्नसात्वं रम्भाभिराम शुभगोरुगता भवेम इत्युङ्गकां वितनुषे नु रमां हयास्य। आकुञ्चिताङ्घ्रिरुचिरोरुतले निविष्टा पादौ प्रसार्य भवदेकपदेन साकं लक्ष्मीस्तव त्रिपदभूतिमदो व्यनक्ति दिव्यान्यतेति किमिदं श्रुतिवाग्विरुद्धं कुर्चिः कृशस्तदुदरं परिकीर्त्यतेऽसौ वक्षो विशालमत भाति तरामद्वारम् आद्ये जगन्ति जगतां जननी परस्मिन् इत्यौचिती च जनतां नितरां दिनोति। कण्ठं विलोक्य कमनीयमयं च कम्बुः वक्षो विलोक्य जगतां जननीं तथाङ्गे द्वेधा निजाकृतिमहो भवतः शरीरे लीलावतीमिह विभाव्य मुद्रं प्रयाति। अङ्कं विहाय तव दक्षिणमापकस्मात् वामं रमा हयमुखेति विमृश्य चेतः पाणिं तवाति मधुरं शुभबोधमुद्रं संवीक्षितुं विशदमित्यत निश्चिनोति। स्वामिन् करेण कलयन्निह बोधमुद्राम् उच्चैः करेण कलयं च सुदर्शनं किम् उच्चैः सुदर्शनमुपागत शिष्यवर्गं सम्बोधयस्यति तरामिति चिन्तयामि। अस्मिन् करे वहसि शोभनबोधमुद्राम् अन्यत्र बोधमयकम्बुमतीव युक्तम् अन्यत्र पुस्तकमिदं तदिवेदमासीत् नासाम्प्रतं किमपि कर्मणि ते किल स्यात्। लक्ष्मी च शङ्कश्च समुद्रजातौ एकत्र पार्श्वे तदिमो विदत्से लक्ष्मीं यथा वक्षसि कौस्तुभं च लक्ष्मीं च चन्द्रं च यथा स्वचित्ते चन्द्रः किलायं हृदयात्तवाभूत् लक्ष्मीतुरङ्गानन तत्कृतज्ञः अन्तर्विदत्ते सततं भवन्तं कलानिधिस्तेन जगत्प्रसिद्धः। चक्षुर्गोचरतां गतं ममं सदा तत्स्यात् हायास्यं मुद्रां बोधकरीं करेण करयोः चक्रं सहस्रार्कभं शङ्खं तं धवलं सहस्रशशिभं पुस्तं च हस्ते परे विद्यानां निलयं ददत् परतरं वाग्देवता वन्दितं श्वेतं किञ्चन बाजिराजवदनं वाग्देवता वन्दितं वामाङ्कस्थितवारिराशितनयं वेदान्तविद्यानिधिं चान्द्रं बिम्बमुपाश्रितं श्रितवशं चक्रं च शङ्खं तथा मुद्रां बोधकरीं च पुस्तकमणिं बिभ्रत् महासंश्रये। स्वामिन् किं स भवान् विदाय वनितां वाराशिकन्यामिमां वामाङ्के भगवन् धरं च सुभगं वामे करे कोमले ताभ्यां वाचमहो रसोगभरितां व्याख्यानमुद्रां वहन् प्रीत्यां तां विवृणोति तत्र च प्रमाणुचैरदश्री स्थिता विद्यां विग्रहसंयुतामिव रमां वामाङ्क भागस्थितां विद्यारूपमिमं च शङ्खमतलं वामैकपाणिस्थितं विद्याधारिणमेव पुस्तकमणिं वामान्यपाणिस्थितं विद्यादानवधान्यवाजिवदन त्वं राजसे लालयन् वाराशेषस्तनयां वहन्नति
पूर्णान्तरः वाराशेस्तनये वसन्नपि तथा सन्नन्द्रतोर्वारिधिः वाग्देवी द्रुतपादपङ्कजयुगो वाचामयं नायको वाचां काञ्चनधोरणीमपि वहन् वाज्याननो वर्धते योषालङ्कृतमञ्जुलाङ्कमधुरः शेषासनावस्थितः भाषानाथसमीरताङ्घ्रियुगलो दोषादिपान्तिरिस्थितः हेषावेशसमस्तवेदनिवः घोषान् चिपन् वादिनां शोषायागजलाशयस्य नितरां तोषाय च स्यात् स नः श्रीमन्वाजिमुखेति वारिधि सुता सम्भूषिताङ्केति च स्वामिन् वागधिपेति वादविघ्नतो विद्योतमानेति च वाराशेरुदिते सुधामयतनौ वासं भजन्तं नवं वारं वारमियं भवन्तमनघं जिह्नां गृणातु स्वयं हे लक्ष्मी हयवक्त्र मामकमनस्ते मन्दुरा शोभना यस्मिन् फल्गुपदार्थलोभजडता तृण्येति विद्योतते आस्वाद्य स्वयमञ्जसा तव गिरं सन्तुष्टचित्तो भवान् कामं तत्र करोतु शुद्धिमतिमे सेयं सती प्रार्थना हयमुखविंशतिरेषा मानिदिक विनाथ मंजु वागुदिता वाणी मथुरां सार्तां पठतां दातुं सौकौतुका जयति इति श्री हयग्रीव विंशतिः समाप्ता।